सुप्रभातं सर्वेभ्यः सर्वाभ्यश्च नमो नमः। नारायणीयं द्वितीयसर्गस्य तृतीयः श्लोकः। यत्रैलोक्यमयीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरम् माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतो अप्याश्चर्यं भुवने न कस्य कुतुकम् पुष्णाति विष्णो विभो अप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। भो सर्वव्यापक विभो, आश्चर्यानाम् आश्चर्यकरं भवतः रूपं दृष्ट्वा जगति कस्य मनः सम्मोहितो न भवति। त्रिलोकैः सर्वोत्कृष्टवस्तुभिरधिकम् उत्कृष्टं भवद्रूपं रूपसौन्दर्यकान्तिमाधुर्यादिगुणैः भवान् सर्वाकर्षकः अस्ति, भवतः रूपेण सर्वान् त्वं सम्मोहयति इति।